Welcome to learning the Bhagavad Gita, chapter 8, texts 1 through 14. Srimad Bhagavad Gita Dhyan Vandan. Om Partaya Pratibodhitam Bhagavata Narayane Swayam Vyasena Gratitam Purana Munina मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी मम्ब त्वाम् अनुसन्ददामि भगवत् गीते भवेद्वैषिणम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुत स्तुन्वन्ति दिवैस्तवै वेदैः साङ्गपदः क्रमोपनिषदैः गायन्ति यं सामगा ध्यानावस्थितदद्गतेन मनसा पश्यन्ति यं योगिनो यशान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। ओम श्री परमात्मने नमः। अतस्तमोध्याय अक्षर ब्रह्म योग। अर्जुन महाराज उवाच। चैप्टर 8 टेक्स्ट नंबर 1। किम तद ब्रह्म किम अध्यात्मम किम तद ब्रह्म किम अध्यात्मम किम तद ब्रह्म किम अध्यात्मम किम कर्म पुरुषोत्तम किम कर्म पुरुषोत्तम किम कर्म पुरुषोत्तम किम कर्म पुरुषोत्तम किम तद ब्रह्म किम अध्यात्मम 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 किम कर्म पुरुषोत्तम अधिभूतम च किम प्रोक्तम अधिभूतम च किम प्रोक्तम अधिभूतम च किम प्रोक्तम अधिदैवम किमुच्यते अधिदैवम किमुच्यते अधिदैवम किमुच्यते अधिभूतम च किम प्रोक्तम अधिदैवम किमुच्यते अधिभूतम च किम प्रोक्तम अधिदैवम किमुच्यते अधिभूतम च किम प्रोक्तम अधिदैवम किमुच्यते
अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। Chapter 8, text number 2. अधियज्ञः कथं कोत्र अधियज्ञः कथं कोत्र अधियज्ञः कथं कोत्र। देहेऽस्मिन् मधुसूदन देहेऽस्मिन् मधुसूदन देहेऽस्मिन् मधुसूदन देहेऽस्मिन् मधुसूदन। अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन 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 अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन। प्रयाणकाले च कथं प्रयाणकाले च कथं प्रयाणकाले च कथं। ज्ञेयोऽसि नियतात्मभिः ज्ञेयोऽसि नियतात्मभिः ज्ञेयोऽसि नियतात्मभिः ज्ञेयोऽसि नियतात्मभिः। प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः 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 प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्री भगवान उवाच अक्षरं ब्रह्म परमम् अक्षरं ब्रह्म परमम् अक्षरं ब्रह्म परमम् अक्षरं ब्रह्म परमम्। स्वभावोऽध्यात्मम् उच्यते स्वभावोऽध्यात्मम् उच्यते स्वभावोऽध्यात्मम् उच्यते स्वभावोऽध्यात्मम् उच्यते। अक्षरं ब्रह्म परमम् स्वभावोऽध्यात्मम् उच्यते अक्षरं ब्रह्म परमम् स्वभावोऽध्यात्मम् उच्यते। अक्षरं ब्रह्म परमम् स्वभावोऽध्यात्मम् उच्यते अक्षरं ब्रह्म परमम् स्वभावोऽध्यात्मम् उच्यते
अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मम् उच्यते। भूत भावोद्भव करो, भूत भावोद्भव करो, भूत भावोद्भव करो, भूत भावोद्भव करो। विसर्गः कर्म संनितः, विसर्गः कर्म संनितः, विसर्गः कर्म संनितः, विसर्गः कर्म संनितः। भूत भावोद्भव करो, विसर्गः कर्म संनितः, भूत भावोद्भव करो, विसर्गः कर्म संनितः, भूत भावोद्भव करो, विसर्गः कर्म संनितः, भूत भावोद्भव करो, विसर्गः कर्म संनितः। अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मम् उच्यते। भूत भावोद्भव करो, विसर्गः कर्म संनितः। अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मम् उच्यते। भूत भावोद्भव करो, विसर्गः कर्म संनितः। अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मम् उच्यते। भूत भावोद्भव करो, विसर्गः कर्म संनितः। अक्षरं ब्रह्म परमं स्वभावोऽध्यात्मम् उच्यते। भूत भावोद्भव करो, विसर्गः कर्म संनितः। Chapter 8, text number 4. अधिभूतं क्षरो भावः, अधिभूतं क्षरो भावः, अधिभूतं क्षरो भावः। पुरुषश्चादिदैवतं, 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 पुरुषश्चादिदैवतं। अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्। अधियज्ञो हमेवात्र, अधियज्ञो हमेवात्र, अधियज्ञो हमेवात्र, अधियज्ञो हमेवात्र। देहे देह वृतांवर, देहे देह वृतांवर, देहे देह वृतांवर। अधियज्ञो हमेवात्र, देहे देह वृतांवर, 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 अधियज्ञो हमेवात्र, देहे देह वृतांवर। अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधियज्ञो हमेवात्र, देहे देह वृतांवर। अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधियज्ञो हमेवात्र, देहे देह वृतांवर। अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधियज्ञो हमेवात्र, देहे देह वृतांवर। अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम्, अधियज्ञो हमेवात्र, देहे देह वृतांवर। Chapter 8, text number 5. अंतकाले च मामेव, अंतकाले च मामेव, अंतकाले च मामेव, अंतकाले च मामेव। स्मरन् मुक्त्वा कलेवरम्,
स्मरन् मुक्त्वा कलेवरम्, स्मरन् मुक्त्वा कलेवरम्, स्मरन् मुक्त्वा कलेवरम्। अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरम्, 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 अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरम्। यह प्रयाति समद्भावम्, यह प्रयाति समद्भावम्, यह प्रयाति समद्भावम्। याति नास्त्यत्र संशयः, याति नास्त्यत्र संशयः, याति नास्त्यत्र संशयः, याति नास्त्यत्र संशयः। यह प्रयाति समद्भावम्, याति नास्त्यत्र संशयः, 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 यह प्रयाति समद्भावम्, याति नास्त्यत्र संशयः। अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरम्, यह प्रयाति समद्भावम्, याति नास्त्यत्र संशयः। अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरम्, यह प्रयाति समद्भावम्, याति नास्त्यत्र संशयः। अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरम्, यह प्रयाति समद्भावम्, याति नास्त्यत्र संशयः। Chapter 8, text number 6. यम यम वापि स्मरन् भावम्, यम यम वापि स्मरन् भावम्, यम यम वापि स्मरन् भावम्। त्यजत्यन्ते कलेवरम्, त्यजत्यन्ते कलेवरम्, त्यजत्यन्ते कलेवरम्, त्यजत्यन्ते कलेवरम्। यम यम वापि स्मरन् भावम्, त्यजत्यन्ते कलेवरम्, यम यम वापि स्मरन् भावम्, त्यजत्यन्ते कलेवरम्। यम यम वापि स्मरन् भावम्, त्यजत्यन्ते कलेवरम्, यम यम वापि स्मरन् भावम्, त्यजत्यन्ते कलेवरम्, यम यम वापि स्मरन् भावम्, त्यजत्यन्ते कलेवरम्। तम तमेवैति कौन्तेय, तम तमेवैति कौन्तेय, तम तमेवैति कौन्तेय, तम तमेवैति कौन्तेय। सदा तद्भाव भावितः, सदा तद्भाव भावितः, सदा तद्भाव भावितः। तम तमेवैति कौन्तेय, सदा तद्भाव भावितः, तम तमेवैति कौन्तेय, सदा तद्भाव भावितः। तम तमेवैति कौन्तेय, सदा तद्भाव भावितः, तम तमेवैति कौन्तेय, सदा तद्भाव भावितः, तम तमेवैति कौन्तेय, सदा तद्भाव भावितः, तम तमेवैति कौन्तेय, सदा तद्भाव भावितः। यम यम वापि स्मरन् भावम्, त्यजत्यन्ते कलेवरम्, तम तमेवैति कौन्तेय, सदा तद्भाव भावितः। यम यम वापि स्मरन् भावम्, त्यजत्यन्ते कलेवरम्,
तं तमेवैति कौन्तेय सदा तद्भाव भावितः। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भाव भावितः। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भाव भावितः। Chapter 8, text number 7. तस्मात् सर्वेषु कालेषु, तस्मात् सर्वेषु कालेषु, तस्मात् सर्वेषु कालेषु, तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च, मामनुस्मर युध्य च, मामनुस्मर युध्य च, मामनुस्मर युध्य च। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च, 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 तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च। मय्यर्पित मनोबुद्धिर्, मय्यर्पित मनोबुद्धिर्, मय्यर्पित मनोबुद्धिर्, मय्यर्पित मनोबुद्धिर्। मामे वैश्य च संशयम्, मामे वैश्य च संशयम्, मामे वैश्य च संशयम्। मय्यर्पित मनोबुद्धिर् मामे वैश्य च संशयम्, मय्यर्पित मनोबुद्धिर् मामे वैश्यस्य संशयम्, मय्यर्पित मनोबुद्धिर् मामे वैश्यस्य संशयम्, मय्यर्पित मनोबुद्धिर् मामे वैश्यस्य संशयम्। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च, मय्यर्पित मनोबुद्धिर् मामे वैश्यस्य संशयम्। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च, मय्यर्पित मनोबुद्धिर् मामे वैश्यस्य संशयम्। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च, मय्यर्पित मनोबुद्धिर् मामे वैश्यस्य संशयम्। Chapter 8, text number 8. अभ्यास योग युक्तेन, अभ्यास योग युक्तेन, अभ्यास योग युक्तेन, अभ्यास योग युक्तेन। चेतसा नान्यगामिना, चेतसा नान्यगामिना, चेतसा नान्यगामिना, चेतसा नान्यगामिना। अभ्यास योग युक्तेन चेतसा नान्यगामिना, अभ्यास योग युक्तेन चेतसा नान्यगामिना। अभ्यास योग युक्तेन चेतसा नान्यगामिना, अभ्यास योग युक्तेन चेतसा नान्यगामिना, अभ्यास योग युक्तेन चेतसा नान्यगामिना। परमं पुरुषं दिव्यं, परमं पुरुषं दिव्यं, परमं पुरुषं दिव्यं। याति पार्थानुचिन्तयन्, याति पार्थानुचिन्तयन्, याति पार्थानुचिन्तयन्, याति पार्थानुचिन्तयन्। परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्, परमं पुरुषं दिव्यं
याति पार्थानुचिन्तयन् परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् अभ्यास योग युक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् अभ्यास योग युक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् अभ्यास योग युक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। Chapter 8, text number 9. कविं पुराणा मनुषासितार कविं पुराण मनुषासितारम कविं पुराण मनुषासितारम कविं पुराण मनुषासितारम अनोरणीयांसम अनुस्मरेद्यः अनोरणीयांसम अनुस्मरेद्यः अनोरणीयांसम अनुस्मरेद्यः कविं पुराणाम अनुशासितारम अनोरणीयांसम अनुस्मरेद्यः कविं पुराणम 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 अनुशासितारम अनोरणीयांसम अनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् सर्वस्य दातारमचिन्त्य रूपम् सर्वस्य दातारमचिन्त्य रूपम् सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् आदित्यवर्णं तमसः परस्तात् आदित्यवर्णं तमसः परस्तात् सर्वस्य दातारमचिन्त्य रूपम् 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 आदित्यवर्णं तमसः परस्तात् कविं पुराणम अनुशासितारम अनोरणीयांसम अनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् कविं पुराणम अनुशासितारम अनोरणीयांसम अनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् कविं पुराणम अनुशासितारम अनोरणीयांसम अनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। Chapter 8, text number 10. प्रयाण काले मनसाचलेन प्रयाण काले मनसाचलेन प्रयाण काले मनसाचलेन प्रयाण काले मनसाचलेन भक्त्या युक्तो योग बलेन चैव भक्त्या युक्तो योग बलेन चैव भक्त्या युक्तो योग बलेन चैव
प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। सतम परम पुरुषमुपैति दिव्यम। सतम परम पुरुषमुपैति दिव्यम। सतम परम पुरुषमुपैति दिव्यम। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। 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 सतम परम पुरुषमुपैति दिव्यम। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। सतम परम पुरुषमुपैति दिव्यम। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। ततम परम पुरुषमुपैति दिव्यम। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। ततम परम पुरुषमुपैति दिव्यम। प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव। भ्रुवोर मध्ये प्राणमावेश्य सम्यक। ततम परम पुरुषमुपैति दिव्यम। चैप्टर 8 टेक्स्ट नंबर 11। यदक्षरम वेदविदो वदन्ति। यदक्षरम वेदविदो वदन्ति। यदक्षरम वेदविदो वदन्ति। विशन्ति यत् यतयो वीतरागाः। विशन्ति यत् यतयो वीतरागाः। विशन्ति यद् यतयो वीतरागाः। विशन्ति यद् यतयो वीतरागाः। यदक्षरम वेदविदो वदन्ति। विशन्ति यत् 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 यतयो वीतरागाः। यदिच्छन्तो ब्रह्मचर्यं चरन्ति। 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 तत्ते पदं संग्रहेण प्रवक्षे। तत्ते पदं संग्रहेण प्रवक्षे। तत्ते पदं संग्रहेण प्रवक्षे। यदिच्छन्तो ब्रह्मचर्यं चरन्ति। तत्ते पदं संग्रहेण प्रवक्षे। यदिच्छन्तो ब्रह्मचर्यं चरन्ति। तत्ते पदं संग्रहेण प्रवक्षे। यदिच्छन्तो ब्रह्मचर्यं चरन्ति।
तत्ते पदम संग्रहेण प्रवक्षे। यदक्षरम वेदविदो वदन्ति विशन्ति यत् यतयो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदम संग्रहेण प्रवक्षे। यदक्षरं वेदविदो वदन्ति विशन्ति यत् यतयो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदम संग्रहेण प्रवक्षे। यदक्षरं वेदविदो वदन्ति विशन्ति यत् यतयो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदम संग्रहेण प्रवक्षे। भगवद गीता चैप्टर 8 टेक्स्ट नंबर 12। सर्वद्वाराणि संयम्य सर्वद्वाराणि संयम्य सर्वद्वाराणि संयम्य मनोरुधि निरुध्य च मनोरुधि निरुध्य च मनोरुधि निरुध्य च मनोरुधि निरुध्य च। सर्वद्वाराणि संयम्य मनोरुधि निरुध्य च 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 सर्वद्वाराणि संयम्य मनोरुधि निरुध्य च। मूर्धन्यदायात्मनः प्राणम् मूर्धन्यदायात्मनः प्राणम् मूर्धन्यदायात्मनः प्राणम् मूर्धन्यदायात्मनः प्राणम् मूर्धन्यदायात्मनः प्राणम्। अस्तितो योगधारणाम् अस्तितो योगधारणाम् अस्तितो योगधारणाम् अस्तितो योगधारणाम्। मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम् मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम्। मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम् मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम् मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोरुधि निरुध्य च मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोरुधि निरुध्य च मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोरुधि निरुध्य च मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोरुधि निरुध्य च मूर्धन्यदायात्मनः प्राणम् अस्तितो योगधारणाम्। भगवद गीता चैप्टर 8 टेक्स्ट नंबर 13। ओमित्यकाक्षरं ब्रह्म ओमित्यकाक्षरं ब्रह्म ओमित्यकाक्षरं ब्रह्म ओमित्यकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् व्याहरन् मामनुस्मरन् व्याहरन् मामनुस्मरन् व्याहरन् मामनुस्मरन्। ओमित्यकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् ओमित्यकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। ओमित्यकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् ओमित्यकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् ओमित्यकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् ओमित्यकाक्षरं ब्रह्म
व्याहरन् मामनुस्मरन्। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। यह प्रयाति त्यजन् देहम्। यह प्रयाति त्यजन् देहम्। यह प्रयाति त्यजन् देहम्। यह प्रयाति त्यजन् देहम्। सयाति परमां गतिम्। सयाति परमां गतिम्। सयाति परमां गतिम्। यह प्रयाति त्यजन् देहम्। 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 सयाति परमां गतिम्। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। यह प्रयाति त्यजन् देहम्। सयाति परमां गतिम्। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। यह प्रयाति त्यजन् देहम्। सयाति परमां गतिम्। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। यह प्रयाति त्यजन् देहम्। सयाति परमां गतिम्। भगवद गीता चैप्टर 8 टेक्स्ट नंबर 14। अनन्यचेताः सततम्। अनन्यचेताः सततम्। अनन्यचेताः सततम्। अनन्यचेताः सततम्। यो मां स्मरति नित्यशः। यो मां स्मरति नित्यशः। अनन्यचेताः सततम्। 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 यो मां स्मरति नित्यशः। तस्याहं सुलभः पार्थ। तस्याहं सुलभः पार्थ। तस्याहं सुलभः पार्थ। तस्याहं सुलभः पार्थ। नित्ययुक्तस्य योगिनः। नित्ययुक्तस्य योगिनः। नित्ययुक्तस्य योगिनः। तस्याहं सुलभः पार्थ। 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 नित्ययुक्तस्य योगिनः। अनन्यचेताः सततं यो मां स्मरति नित्यशः। तस्याहं सुलभः पार्थ। नित्ययुक्तस्य योगिनः। अनन्यचेताः सततं यो मां स्मरति नित्यशः। तस्याहं सुलभः पार्थ। नित्ययुक्तस्य योगिनः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।